श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सप्तदश सर्गः राक्षसी परिवारः ततः कुमुदषण्डाभो निर्मलो निर्मलं स्वयं ततः कुमुदषण्डाभो निर्मलो निर्मलं स्वयं प्रजगामनभश्चन्द्रो हंसो नीलमिवोदकम् प्रजगामनभश्चन्द्रो हंसो नीलमिवोदकम् ततः कुमुदषण्डाभो निर्मलो निर्मलं स्वयं प्रजगामनभश्चन्द्रो हंसो नीलमिवोदकम् साचिव्यमिव कुर्वन्स प्रभया निर्मलप्रभः साचिव्यमिव कुर्वन्स प्रभया निर्मलप्रभः चन्द्रमारश्मिभिः शीतैः सिषेवे पवनात्मजम् चन्द्रमारश्मिभिः शीतैः सिषेवे पवनात्मजम् साचिव्यमिव कुर्वन्स प्रभया निर्मलप्रभः चन्द्रमारश्मिभिः शीतैः सिषेवे पवनात्मजम् सददश ततः सीता पूर्णचन्द्रनिभाननाम् सददर्श ततः सीता पूर्णचन्द्रनिभाननाम् शोकभारैरिवन्यस्ताम् भारैर्नावमिवाम्भसि शोकभारैरिवन्यस्ताम् भारैर्नावमिवाम्भसि सददर्श ततः सीताम् पूर्णचन्द्रनिभाननाम् शोकभारैरिवन्यस्ताम् भारैर्नावमिवाम्भसि दिदृक्षमाणो वैदेहीम् हनुमान् पवनात्मजः दिदृक्षमाणो वैदेहीम् हनुमान् पवनात्मजः सददर्शा विदूरस्था राक्षसीर्घोरदर्शनाः सददर्शा विदूरस्था राक्षसीर्घोरदर्शनाः दिदृक्षमाणो वैदेहीम् हनुमान् पवनात्मजः सददर्शा विदूरस्था राक्षसीर्घोरदर्शनाः एकाक्षीम् एककर्णां च कर्णप्रावरणां तथा एकाक्षीमेककर्णां च कर्णप्रावरणां तथा अकर्णां शङ्कुकर्णां च मस्तकोच्छ्वासनासिकाम् अकर्णां शङ्कुकर्णां च मस्तकोच्छ्वासनासिकाम् एकाक्षीमेककर्णां च कर्णप्रावरणां तथा अकर्णां शङ्कुकर्णां च
मस्तकोच्छ्वासनासिकाम् अतिकायोत्तमाङ्गीं च अधिकायोत्तमाङ्गीम् च तनुदीर्घशिरोधराम् तनुदीर्घशिरोधराम् अतिकायोत्तमाङ्गीं च अधिकायोत्तमाङ्गीम् च तनुदीर्घशिरोधराम् तनुदीर्घशिरोधराम् ध्वस्तकेशीं तथा केशीं ध्वस्तकेशीम् तथा केशीम् केशकम्बलधारिणीं केशकम्बलधारिणीम् ध्वस्तकेशीं तथा केशीं ध्वस्तकेशीम् तथा केशीम् केशिकम्बलधारिणीं केशकम्बलधारिणीम् अधिकायोत्तमाङ्गीम् च तनुदीर्घशिरोधराम् ध्वस्तकेशीम् तथा केशीम् केशकम्बलधारिणीम् लम्बकर्णललाटां च लम्बकर्णललाटाम् च लम्बोदरपयोधरां लम्बोदरपयोधराम् लम्बकर्णललाटां च लम्बकर्णललाटाम् च लम्बोदरपयोधरां लम्बोदरपयोधराम् लम्बोष्टीं चुबुकोष्टीं च लम्बोष्टीम् चुबुकोष्टीम् च लम्बास्यां लम्बजानुकां लम्बास्याम् लम्बजानुकाम् लम्बोष्टीं चुबुकोष्टीं च लम्बोष्टीम् चुबुकोष्टीम् च लम्बास्यां लम्बजानुकां लम्बास्याम् लम्बजानुकाम् लम्बकर्णललाटाम् च लम्बोदरपयोधराम् लम्बोष्टीम् चुबुकोष्टीम् च लम्बास्याम् लम्बजानुकाम् ह्रस्वां दीर्घां तथा कुब्जां ह्रस्वाम् दीर्घाम् तथा कुब्जाम् विकटां वामनां तथा विकटाम् वामनाम् तथा ह्रस्वां दीर्घां तथा कुब्जां ह्रस्वाम् दीर्घाम् तथा कुब्जाम् विकटां वामनां तथा विकटाम् वामनाम् तथा करालां भुग्नवक्त्रां च करालाम् भुग्नवक्त्राम् च पिङ्गाक्षीं विकृताननां पिङ्गाक्षीम् विकृताननाम् करालां भुग्नवक्त्रां च करालाम् भुग्नवक्त्राम् च पिङ्गाक्षीं विकृताननां पिङ्गाक्षीम् विकृताननाम् ह्रस्वाम् दीर्घाम् तथा कुब्जाम् विकटाम् वामनाम् तथा करालाम् भुग्नवक्त्राम् च पिङ्गाक्षीम् विकृताननाम् विकृता पिङ्गला कालीः विकृता पिङ्गला कालीः क्रोधना कलहप्रियाः क्रोधना कलहप्रियाः विकृता पिङ्गला कालीः विकृता पिङ्गला कालीः क्रोधना कलहप्रियाः क्रोधना कलहप्रियाः कालाय समहाशूल कालाय समहाशूल कूटमुद्गरधारिणीः कूटमुद्गरधारिणीः कालाय समहाशूल कालाय समहाशूल कूटमुद्गरधारिणीः कूटमुद्गरधारिणीः विकृता पिङ्गला कालीः क्रोधना कलहप्रियाः कालाय समहाशूल कूटमुद्गरधारिणीः वराहमृगशार्दूल वराहमृगशार्दूल महिषाजशिवामुखीः महिषाजशिवामुखीः वराहमृगशार्दूल वराहमृगशार्दूल महिषाजशिवामुखीः महिषाजशिवामुखीः गजोष्ट्रहयपादीश्च गजोष्ट्रहयपादीश्च निखातशिरसोपराः निखातशिरसोपराः गजोष्ट्रहयपादीश्च गजोष्ट्रहयपादीश्च निखातशिरसोपराः निखातशिरसोपराः वराहमृगशार्दूल महिषाजशिवामुखीः गजोष्ट्रहयपादीश्च निखातशिरसोपराः एकः
एकहस्तैकपादाश्च एकहस्तैकपादाश्च करकर्ण्यश्वकर्णिकाः करकर्ण्यश्वकर्णिकाः एकहस्तैकपादाश्च एकहस्तैकपादाश्च करकर्णश्वकर्णिकाः करकर्ण्यश्वकर्णिकाः गोकर्णीर्हस्तिकर्णीश्च गोकर्णीर्हस्तिकर्णीश्च हरिकर्णीस्तथा पराः हरिकर्णीस्तथा पराः गोकर्णीर्हस्तिकर्णीश्च गोकर्णीर्हस्तिकर्णीश्च हरिकर्णीस्तथा पराः हरिकर्णीस्तथा पराः एकहस्तैकपादाश्च करकर्ण्यश्वकर्णिकाः गोकर्णीर्हस्तिकर्णीश्च हरिकर्णीस्तथा पराः अनासा अतिनासाश्च अनासा अतिनासाश्च तिर्यङ्नासा विनासिकाः तिर्यङ्नासा विनासिकाः अनासा अतिनासाश्च अनासा अतिनासाश्च तिर्यङ्नासा विनासिकाः तिर्यङ्नासा विनासिकाः गजसन्निभनासाश्च गजसन्निभनासाश्च ललाटोच्छ्वासनासिकाः ललाटोच्छ्वासनासिकाः गजसन्निभनासाश्च गजसन्निभनासाश्च ललाटोच्छ्वासनासिकाः ललाटोच्छ्वासनासिकाः अनासा अतिनासाश्च तिर्यङ्नासा विनासिकाः गजसन्निभनासाश्च ललाटोच्छ्वासनासिकाः हस्तिपादा महापादा हस्तिपादा महापादा गोपादाः पादचूलिकाः गोपादा पादचूलिकाः हस्तिपादा महापादा हस्तिपादा महापादा गोपादाः पादचूलिकाः गोपादा पादचूलिकाः अतिमात्रशिरोग्रीवा अधिमात्रशिरोग्रीवा अतिमात्रकुचोदरीः अधिमात्रकुचोदरीः अतिमात्रशिरोग्रीवा अधिमात्रशिरोग्रीवा अतिमात्रकुचोदरीः अधिमात्रकुचोदरीः हस्तिपादा महापादा गोपादा पादचूलिकाः अधिमात्रशिरोग्रीवा अधिमात्रकुचोदरीः अतिमात्रासनेत्राश्च अधिमात्रास्य नेत्राश्च दीर्घजिह्वा नखास्तथा दीर्घजिह्वानकास्तथा अतिमात्रास्य नेत्राश्च अधिमात्रास्य नेत्राश्च दीर्घजिह्वा नखास्तथा दीर्घजिह्वानकास्तथा अजामुखीर्हस्तिमुखीर् अजामुखीर्हस्तिमुखीर् गोमुखे सुखरीमुखीः गोमुखी सुकरीमुखीः अजामुखीर्हस्तिमुखीर् अजामुखीर्हस्तिमुखीर् गोमुखे सुकरीमुखीः गोमुखी सुकरीमुखीः अधिमात्रास्य नेत्राश्च दीर्घजिह्वानकास्तथा अजामुखीर्हस्तिमुखीर् गोमुखी सुकरीमुखीः हयोष्ट्रखरवक्त्राश्च हयोष्ट्रकरवक्त्राश्च राक्षसीर्घोरदर्शनाः राक्षसीर्घोरदर्शनाः हयोष्ट्रखरवक्त्राश्च हयोष्ट्रकरवक्त्राश्च राक्षसीर्घोरदर्शनाः राक्षसीर्घोरदर्शनाः शूलमुद्गरहस्ताश्च शूलमुद्गरहस्ताश्च क्रोधनाकलहप्रियाः क्रोधनाकलहप्रियाः शूलमुद्गरहस्ताश्च शूलमुद्गरहस्ताश्च क्रोधनाकलहप्रियाः क्रोधनाकलहप्रियाः शूलमुद्गरहस्ताश्च शूलमुद्गरहस्ताश्च क्रोधनाकलहप्रियाः क्रोधनाकलहप्रियाः हयोष्ट्रकरवक्त्राश्च राक्षसीर्घोरदर्शनाः शूलमुद्गरहस्ताश्च
क्रोधना कलहप्रियाः कराळा धूम्रकेशीश्च कराला धूम्रकेशीश्च राक्षसीर्विकृताननाः राक्षसीर्विकृताननाः कराला धूम्रकेशीश्च कराला धूम्रकेशीश्च राक्षसीर्विकृताननाः राक्षसीर्विकृताननाः पिबन्ति सततं पानम् पिबन्ति सततं पानं सदा मांससुराप्रियाः सदा मांससुराप्रियाः पिबन्ति सततं पानम् पिबन्ति सततं पानं सदा मांससुराप्रियाः सदा मांससुराप्रियाः कराला धूम्रकेशीश्च राक्षसीर्विकृताननाः पिबन्ति सततं पानं सदा मांससुराप्रियाः मांसशोणितदिग्धाङ्गी मांसशोणितदिग्धाङ्गी मांसशोणितभोजनाः मांसशोणितभोजनाः मांसशोणितदिग्धाङ्गी मांसशोणितदिग्धाङ्गी मांसशोणितभोजनाः मांसशोणितभोजनाः ताददर्श कपिश्रेष्ठः ताददर्शकविश्रेष्ठः रोमहर्षणदर्शनाः रोमहर्षणदर्शनाः ताददर्श कपिश्रेष्ठः ताददर्शकविश्रेष्ठः रोमहर्षणदर्शनाः रोमहर्षणदर्शनाः मांसशोणितदिग्धाङ्गी मांसशोणितभोजनाः ताददर्शकविश्रेष्ठः रोमहर्षणदर्शनाः स्कन्दवन्तमुपासीनाः स्कन्दवन्तमुपासीनाः परिवार्य वनस्पतिम् परिवार्य वनस्पतिम् स्कन्धवन्तमुपासीनाः स्कन्दवन्तमुपासीनाः परिवार्य वनस्पतिम् परिवार्य वनस्पतिम् तस्याधस्ता च तां देवीम् तस्याधस्ता च तां देवीम् राजपुत्रीमनिन्दिताम् राजपुत्रीमनिन्दिताम् तस्याधस्ता च तां देवीम् तस्याधस्ता च तां देवीम् राजपुत्रीमनिन्दिताम् राजपुत्रीमनिन्दिताम् स्कन्दवन्तमुपासीनाः परिवार्य वनस्पतिम् तस्याधस्ता च तां देवीम् राजपुत्रीमनिन्दिताम् लक्षयामास लक्ष्मीवान् लक्षयामास लक्ष्मीवान् हनुमान् जनकात्मजाम् हनुमान् जनकात्मजाम् लक्षयामास लक्ष्मीवान् लक्षयामास लक्ष्मीवान् हनुमान् जनकात्मजाम् हनुमान् जनकात्मजाम् निष्प्रभां शोकसन्तप्ताम् निष्प्रभां शोकसन्तप्ताम् मलसङ्कुलमूर्धजाम् मलसङ्कुलमूर्धजाम् निष्प्रभां शोकसन्तप्ताम् निष्प्रभां शोकसन्तप्ताम् मलसङ्कुलमूर्धजाम् मलसङ्कुलमूर्धजाम् लक्षयामास लक्ष्मीवान् हनुमान् जनकात्मजाम् निष्प्रभां शोकसन्तप्ताम् मलसङ्कुलमूर्धजाम् क्षीणपुण्यां च्युतां भूमौ क्षीणपुण्यां च्युतां भूमौ तारां निपतितामिव तारां निपतितामिव क्षीणपुण्यां च्युतां भूमौ क्षीणपुण्यां च्युतां भूमौ तारां निपतितामिव तारां निपतितामिव चारित्रव्यपदेशाढ्यां चारित्रव्यपदेशाढ्यां भर्तृदर्शनदुर्गतां भर्तृदर्शनदुर्गतां चारित्र्यव्यपदेशाढ्यां चारित्रव्यपदेशाढ्यां भर्तृदर्शनदुर्गतां भर्तृदर्शनदुर्गतां क्षीणपुण्यां च्युतां भूमौ तारां निपतितामिव चारित्रव्यपदेशाढ्यां भर्तृदर्शनदुर्गताम्